ध्वजाय नमः मुंजाय नमः मुंजकेशाय नमः केशने नमः हरिकेशाय नमः केशाय नमः गुणाकेशाय नमः सुकेशाय नमः वृद्धकेशाय नमः केश संहारकाय नमः जलेशाय नमः सरेशाय नमः बुद्धेशाय नमः उग्ररूपिणे नमः पुष्पेशाय नमः कुलेशाय नमः केशवाय नमः सुकीर्णाय नमः सूक्ताय नमः रक्तदिग्भाय नमः रागिणे नमः तीर्थरूपाय नमः दीप्ताय नमः दीप्ताय नमः प्रबोधने नमः प्रसन्नाय नमः प्रबोधाय नमः प्रभवे नमः प्रभवे नमः प्रबंधनाय नमः पांधाय नमः प्रमाय नमः प्रथमाय नमः प्रकाशाय नमः प्रतापाय नमः प्रज्वलाय नमः उज्ज्वलाय नमः ज्वालामाल स्वरूपाय नमः ज्वालादित्वाय नमः ज्वालने नमः ज्वालाय नमः कालाय नमः कालमूर्धनाय नमः कालांतकाय नमः कल्पाय नमः करणाय नमः कालाय नमः कालचक्राय नमः चक्राय नमः शतचक्राय नमः चक्रने नमः क्रोधाय नमः कृतांताय नमः विक्रमाय नमः क्रमाय नमः कृत्यने नमः कृत्यवासाय नमः कृतघ्नाय नमः कृतात्मने नमः संग्रमाय नमः कृताय नमः क्रांतलोकत्रयाय नमः अरूपाय नमः हरये नमः परमात्मने नमः अजेयाय नमः आदिदेवाय नमः क्षयाय नमः क्षयाय नमः अघोराय नमः सुघोराय नमः घोरघोराय नमः घोरवीर्याय नमः सुघोराय नमः घोराध्यक्षाय नमः दक्षाय नमः दक्षिणार्ये संभवे नमः अमोघाय नमः गणोघाय नमः अघाय नमः अघारिणे नमः मेघनादाय नमः नयनाय नमः मेघात्मने नमः मेघवाहनरूपाय नमः मेघश्यामाय नमः मालिने नमः व्याळयज्ञोपीताय नमः व्यग्रदेहाय नमः व्याघ्रपादाय नमः व्याघ्रकर्मणे नमः व्यापकाय नमः विरस्याय नमः वीर्याय नमः विश्वसदसे नमः विकीर्णनाय नमः नगरश्रायणाय नमः विश्वक्सेनाय नमः सेनाय नमः विक्रमाय नमः गलाय नमः विरूपाक्षाय नमः धीराय नमः विश्वक्षाय नमः साक्षणे नमः विशोकाय नमः वित्ताय नमः स्थिरवदाय नमः विधाने नमः विधे नमः विजयाय नमः विबुधाय नमः विभवाय नमः विश्वम्भराय नमः वेतरागाय नमः विप्रायाय नमः विटङ्कनाय नमः विपुलाय नमः वीताय नमः विश्वयोगे नमः विडम्बनाय नमः वित्ताय नमः विशुद्धाय नमः देवने नमः विफलाय नमः विवादाय नमः व्याघ्रते नमः विलासाय नमः विकल्पाय नमः महाकल्पतुभ्ये नमः परुकल्पाय नमः कल्पाय नमः कल्पातीताय नमः शिल्पिने नमः कल्पनाय नमः स्वरूपाय नमः भयकल्पाय नमः तडिप्रभाय नमः तारक्ष्याय नमः तरुणाय नमः दर्शने नमः तपनाय नमः अंतरिक्षाय नमः तापत्रयाय नमः तारकाय नमः तमुग्नाय नमः तत्वाय नमः तपस्विने नमः तक्षकाय नमः तरुत्राय नमः तर्ते नमः तरलाय नमः शतरूपाय नमः शांताय नमः ताराय नमः शतवक्त्राक्षाय नमः श्री नमः शांतमूर्तये नमः चतुर्कृतरूपाय नमः शाश्वताय नमः सदात्मने नमः सहस्रशीर्षे नमः सहस्रवदनाय नमः सहस्राक्षाय नमः देवाय नमः सहस्रदिक्पाय नमः महाजिह्वाय नमः सहस्रनामधेयाय नमः सहस्रजह्वाय नमः सहस्रभावाय नमः सहस्रजनाय नमः सहस्र आयुधारिणे नमः स्थूलाय नमः सूक्ष्माय नमः सुक्षीणाय नमः सुरक्षाय नमः सराध्यक्षाय नमः शिवरये नमः धर्माध्यक्षाय नमः लोकाध्यक्षाय नमः अध्यक्षाय नमः शिक्षाय नमः विपक्षये नमः कालाध्यक्षाय नमः दीक्षाय नमः मूलाध्यक्षाय नमः वृक्षजाय नमः मित्राय नमः सुमित्राय नमः विक्रमाय नमः वृक्षघ्नाय नमः मधुघ्नाय नमः भूतघ्नाय नमः भूतवासाय नमः भूतबालाय नमः भूताय नमः भूतवासाय नमः भूतने नमः भूतवेदाय नमः भूताधिपतये नमः भूतग्रहनाशाय नमः भूतंगे नमः महाभूताय नमः भृगवे नमः सर्वभूतात्मने नमः सर्वारिष्टविनाशनाय नमः सर्वसंपत्कराय नमः सर्वधाराय नमः सर्वाय नमः सर्वातिहरये नमः सर्वप्रशान्ताय नमः सर्वसौभ्याग्राय नमः सर्वज्ञानान्ताय नमः सर्वसिद्धिदाय नमः सर्वकार्यनिधायिने नमः सर्वज्ञ विनाशनाय नमः सर्वरोग हारिणे नमः सर्वाभिन्दे नमः सर्वोत्तराय नमः पिंगाक्षाय नमः एकशृंगाय नमः द्विशृंगाय नमः मरीचे नमः विशृंगाय नमः महाशृंगाय तुभ्यं मांगल्याय नमः मग्नाय नमः मंतराय नमः महात्मने नमः महादेवाय महादेवाय नमः मातृंगधराय नमः महामाय प्रसूताय नमः मायने नमः जलशाय नमः महोदराय नमः मंदाय नमः मदनाय नमः मधुकैटभद्रे नमः मधुनाथाय नमः मुरारये नमः महावीर्याय नमः धैर्याय नमः
चित्रवीर्याय नमः चित्रकर्माय नमः चित्राय नमः चित्रभानवे नमः मयातीताय नमः मायाय नमः महावीराय नमः महातेजाय नमः महाबीजाय नमः तेजुग्ने नमः बीजने नमः तेजोमय सिंहाय नमः तेजामय धौतव महापुष्टाय नमः दंष्ट्राय नमः शिविष्ठाय नमः पुष्टाय नमः पुष्टाय नमः परमेष्ठिने नमः विशिष्टाय नमः गरिष्ठाय नमः ज्येष्ठाय नमः ज्येष्ठाय पुष्टाय नमः अमितदेशे नमः सर्वदुष्टान्तकाय नमः वैकुंठाय नमः विकुंठाय नमः केशकंठाय नमः कंठिने नमः कंठीरवाय नमः वंठाय नमः शक्ताय नमः हटाय नमः सत्वत्रिक्ताय नमः कृष्णाय नमः रजोत्रिक्ताय नमः वेदसे नमः तमोत्रिक्ताय नमः रुद्राय नमः रुद्रामते नमः रुद्रजाय नमः राजाय नमः मंत्रराजाय नमः मंत्रिणे नमः त्रिनेत्राय नमः त्रिवर्गाय नमः त्रिधामने नमः त्रिशूलने नमः त्रिकालज्ञानरूपाय नमः त्रिदेहाय नमः त्रिधात्मने नमः सर्वाय नमः अनन्ताय नमः वरदाय नमः रूपाय नमः महाप्राणाय नमः महात्याय नमः निर्विकल्पाय नमः वेद्याय नमः अद्भुताय नमः सत्योजाताय नमः वन्द्याय नमः वैद्याय नमः विद्यालये नमः शुभाय नमः रागिणे नमः योगेश्वराय नमः योगाय नमः योगिताय नमः गन्धर्वाय बलाय नमः प्रभवे नमः माधवाय नमः नाभाय नमः तनाभाय नमः भाग्याय नमः पद्मनेत्राय नमः पद्माय नमः उग्राय नमः पद्मक्रोधाय नमः शुभदाय नमः देवाय नमः ब्रह्मण्याय नमः त्रिवेदने नमः ब्रह्मणे नमः मद्राय नमः लोकस्वामिने नमः रविराय नमः वन्याय नमः लक्ष्मोग्राय नमः वज्राय नमः देवताय नमः विष्णवे नमः प्रभुविष्णवे नमः कृष्णाय नमः महाविष्णवे नमः महानृसिंहाय नमः हरये नमः गिरिजाय नमः अनन्ताय नमः सर्वगाय नमः सर्वेश्वराय नमः मधारतये नमः सत्यधर्माय नमः भयोजनवितीर्णाय नमः भयोजनमायाधाराय नमः मायाधाराय नमः महारूपाय नमः महाउग्राय नमः महारुद्राय नमः महाभुजाय नमः माल्याय नमः महारौद्राय नमः महाकालाय नमः महाबलाय नमः अनन्ताय नमः नारायण नरसिंहाय नमः नारायण वीरसिंहाय नमः नारायण क्रूरसिंहाय नमः नारायण सिंहसिंहाय नमः नारायण व्याघ्रसिंहाय नमः नारायण मत्स्यसिंहाय नारायण भूतसिंहाय नमः नारायण रौद्रसिंहाय नमः भीषणभद्रसिंहाय नमः उग्रभीतसिंहाय नमः निर्मलचित्तसिंहाय नमः निन्दलकालसिंहाय नमः कल्पत्तागिने नमः मायाधाराय नमः चित्तवे नमः प्रभुचित्तवे नमः कल्पत्तागिने नमः धर्महर्तये नमः ज्योत्याय नमः युक्ताय नमः वीर्याय नमः नित्याय नमः नित्यगताय नमः देव्याय नमः महाप्रलयाय नमः करणाय नमः कान्ताय नमः कर्त्रे नमः भद्रे नमः हत्रे नमः हरये नमः गर्वाधाराय नमः मुद्राधराय नमः गोत्रे नमः सचिदानन्दविग्रहाय नमः प्राणदाय नमः యూట్యూబ్ లో డౌన్లోడ్ भद्रसिंहाय नमः ज्योतिर्माय नमः स्वाहाकाराय नमः सुधाकाराय नमः शंकराय नमः कृपानन्दके नमः वाणगे नमः नन्दलाय नमः वेदवेद्याय नमः शंकराय नमः ओंकारस्वरूपाय नमः एकत्वाय नमः अनेकात्मने नमः चतुर्वेदात्मने नमः चतुर्भुजाय नमः चक्रधराय नमः लोकप्रियाय नमः लोकगुरवे नमः लोकस्वामिने नमः लोकनाथाय नमः लोकाध्यक्षाय नमः गृहाध्यक्षाय नमः लोकस्वामिने नमः ब्रह्मपूज्याय नमः विभवे नमः लोककर्त्रे नमः कर्त्रे नमः कर्त्रे नमः अनन्ताय नमः भूषणविग्रहाय नमः दुर्गे नमः दोत्रे नमः नेत्रे नमः शुभदाय नमः रुद्रे नमः मात्रे नमः गुरवे नमः सत्याय नमः सिंहाय नमः श्रीलक्ष्मीनृसिंहिने नमः अनन्ताय नमः रूपाय नमः पंचवक्त्राय नमः रुद्ररूपाय नमः रूपाय नमः योगरूपाय नमः योगिने नमः मायाधाराय नमः योगिने नमः योगपीठस्थिताय नमः योगगम्याय नमः सौम्याय नमः ध्यायसे नमः ओम अनन्ताय नमः धात्रे नमः विधात्रे नमः धातुरूपाय नमः धर्माय नमः धात्रे नमः विधात्रे नमः धनाधनाय नमः धर्माय नमः యూట్యూబ్ లో పెడతాను कान्ताय नमः ओम याभगाय नमः ओम साध्याय नमः कराय नमः कल्पत्ताय नमः विकल्पाय नमः सुकल्पाय नमः परात्पराय नमः मन्मदाय नमः मृगेश्वरणे नमः ओम पद्मगर्भाय नमः भूगर्भाय नमः कृपानन्दके नमः ब्रह्मगर्भाय नमः ओम धनाधराय नमः श्रीगर्भाय नमः भूमे नमः ओम हिरण्यगर्भाय नमः हिरण्यकवच
హిరణ్యవదనే నమః హిరణ్యవర్ణదేహాయ నమః హిరణ్యక్షాయ నమః హిరణ్యకవచనే నమః హిరణ్యవేదనే నమః హిరణ్యవరదాయ నమః హిరణ్యశృంగాయ నమః నిర్మలాయ నమః దుర్గే నమః భైరవాయ నమః దుర్గే నమః భీషణాయ నమః భద్రాయ నమః భూషణాయ నమః దండధరాయ నమః ఓం గన్నమాలనే నమః ఓం జనసింహాయ నమః ఓం సత్యసింహాయ నమః ఓం శ్వేతసింహాయ నమః వేదసింహాయ నమః నీలసింహాయ నమః నీలాయ నమః రక్తసింహాయ నమః ఓం మాయాధరాయ నమః ఓం నిర్లేపాయ నమః ఓం మూలసింహాయ నమః మూలాయ నమః ఓం గర్భాయ నమః ఓం నమాలనే నమః ప్రదాయ నమః ప్రదాయ నమః గవ్యాయ నమః అంతాయ నమః వీరసింహాయ నమః బహుసింహాయ వజనాయ నమః మంచిగా ఉన్నాయా సింహాయ నమః మంచినీళ్ళు ఉన్నాయి కదా మంచినీళ్ళు గ్లాసి నారసింహాయ నమః ఓం గర్భాయ నమః ఓం శ్రీవత్సాంగాయ నమః శ్రీధరాయ నమః సుజయ నమః ఓం గాహాయ నమః సురాయ నమః సురాయ నమః సుదర్శనాయ నమః సుజయ నమః నిర్లేపాయ నమః భగాయ నమః భద్రాయ నమః జాలాగ్యాయ నమః సుధాయ నమః ఆనందాయ నమః సఖ్యాయ నమః సాధ్యాయ నమః ఓం ప్రళయాయ నమః క్షేత్రాయ నమః మృగేశ్కే నమః నగరంసురాయ నమః ధంసురాయ నమః నగేంద్రాయ నమః నగాయ నమః భీమాయ